देवी भागवतं स्कन्दम् 11 अध्यायं 1। नारद उवाच भगवन्भूतभव्येश नारायणसनातन आख्यातं परमाश्चर्यं देवीचरितमुत्तमम्। प्रादुर्भावः परो माधुः कार्यार्थमसुरद्रुहाम् अधिकाराप्तिरुक्तात्र देवी पूर्णकृपावशाद। अधुना श्रोतुमिच्छामि येन प्रीणाति सर्वदा स्वभक्तान् परिपुष्णाति तमाचारं वद प्रभो। श्रीनारायण उवाच शृणु नारद तत्त्वज्ञ सदाचारविधिक्रमं यदनुष्ठानमात्रेण देवी प्रीणाति सर्वदा। प्रातरुद्धाय कर्तव्यं यद्विजेन दिने दिने तदहं सम्प्रवक्ष्यामि द्विजानामुपकारकम्। उदयास्तमयं यावद्विजः सत्कर्म कृद्भवेत् नित्यनैमित्तिकैर्युक्तकाम्यैश्चान्यैरगर्हितैः। आत्मनश्च सहायार्थं पिता माता न तिष्ठति न पुत्रदारा न ज्ञातिर्धर्मस्तिष्ठति केवलम्। तस्माद्धर्मं सहायार्थं नित्यं सञ्चिनुसाधनैः धर्मेणैव सहायात्तु तमस्तरदि दुस्तरम्। आचारः प्रथमो धर्मश्रुत्युक्तस्मार्त एव च तस्मादस्मिन् समायुक्तो नित्यं स्यादात्मनो द्विजः। आचाराल्लभते चायुराचाराल्लभते प्रजाः आचारादन्नमक्षय्यमाचारो हन्ति पातकम्। आचारः परमो धर्मो नृणां कल्याणकारकः इह लोके सुखी भूत्वा परत्र लभते सुखम्। अज्ञानान्धजनानां तु मोहितैर्भ्रामितात्मनां धर्मरूपो महादीपो मुक्तिमार्गप्रदर्शकः। आचारात् प्राप्यते श्रैष्ठ्यमाचारात् कर्म लभ्यते कर्मणो जायते ज्ञानमिति वाक्यं मनोस्मृतं। सर्वधर्मवरिष्ठोऽयमाचारः परमं तपः तदेव ज्ञानमुद्दिष्टं तेन सर्वं प्रसाद्यते। यस्त्वाचारविहीनोऽत्र वर्तते द्विजसत्तमः स शूद्रवद् बहिष्कार्यो यथा शूद्रस्तथैव सः। आचारो द्विविधः प्रोक्तः शास्त्रीयो लौकिकस्तथा उभावपि प्रकर्तव्यो न त्याज्यो शुभमिच्छता। ग्रामधर्मा जातिधर्मा देशधर्मा कुलोद्भवाः परिग्राह्या नृभिः सर्वैर्नैव तां लङ्घयेन्मुने। दुराचारो हि पुरुषो लोके भवति निन्दितः दुःखभागी च सततं व्याधिना व्याप्त एव च। परित्यजेदर्थकामौ यौ स्यादां धर्मवर्जितौ धर्ममप्यसुखोदर्कं लोकविद्विष्टमेव च। नारद उवाच बहुत्वादिह शास्त्राणां निश्चयः स्यात् कथं मुने क्रियत्प्रमाणं तद्ब्रूहि धर्ममार्गविनिर्णये। श्रीनारायण उवाच श्रुतिस्मृति उभे नेत्रे पुराणं हृदयं स्मृतं येदत्रयोक्त एव स्याद्धर्मो नान्यत्र कुत्रचित्।
विरोधो यत्र तु भवेत्त्रयाणां च परस्परं श्रुतिस्तत्र प्रमाणं स्याद्द्वयोर्द्वैधे स्मृतिर्वरा श्रुतिद्वैधं भवेद्यत्र तत्र धर्मावुभौ स्मृतौ स्मृतिद्वैधं तु यत्र स्याद्विषयः कल्प्यतां पृथक् पुराणेषु क्वचिच्चैव तन्त्रदृष्टं यथा तथं धर्मं वदन्ति तं धर्मं गृह्णीयान्न कथञ्चन वेदाविरोधि चेत्तन्त्रं तत्प्रमाणं न संशयः प्रत्यक्षश्रुतिरुद्धं यत्तत्प्रमाणं भवेन्न च सर्वथा वेद एवासौ धर्ममार्गप्रमाणकः तेनाविरुद्धं यत्किञ्चित् तत्प्रमाणं न चान्यथा यो वेदधर्ममुज्झित्य वर्ततेऽन्यप्रमाणतः कुण्डानि तस्य शिक्षार्थं यमलोके वसन्ति हि तस्मात् सर्वप्रयत्नेन वेदोक्तं धर्ममाश्रयेत् स्मृतिः पुराणमन्यद्वा तन्त्रं वा शास्त्रमेव च तन्मूलत्वे प्रमाणं स्यान्नान्यथा तु कदाचन ये कुशास्त्राभियोगेन वर्तयन्तीह मानवान् अधो मुखोर्ध्वपादास्ते यास्यन्ति नरकार्णवं कामाचराः पाशुपदास्तथा वै लिङ्गधारिणः तप्तमुद्राङ्किता ये च वैखानसमतानुगाः ते सर्वे निरयं यान्ति वेदमार्गबहिष्कृताः वेदोक्तमेव सद्धर्मं तस्मात् कुर्यान्नरः सदा उद्धायोद्धाय बोद्धव्यं किं मयाद्य कृतं दत्तं वा दापितं वापि वाक्येनापि च भाषितम् उपपापेषु सर्वेषु पादकेषु महत्स्वपि अवाप्य रजनीयामं ब्रह्मध्यानं समाचरेद ऊरुस्थोत्तानचरणः सव्ये चोरौ तथोत्तरम् उत्तानं किञ्चिदुत्तानं मुखमवष्टभ्य चोरसा निमीलिताक्षः सत्त्वस्थो दन्तैर्दन्तान्न संस्पृशेत् तालुस्थाचलजिह्वश्च संवृतास्य सुनिश्चलः सन्निरुद्धेन्द्रियग्रामो नादिनिम्नस्थितासनः द्विगुणं त्रिगुणं वापि प्राणायाममुपक्रमेत् ततो ध्येयस्थितो योऽसौ हृदये दीपवत्प्रभुः धारयेत्तत्र चात्मानं धारणां धारयेद्बुधः सधूमश्च विधूमश्च सगर्भश्चाप्यगर्भकः सलक्ष्यश्चाप्यलक्ष्यश्च प्राणायामस्तु षड्विधः प्राणायामसमो योगः प्राणायाम इदीरितः शनैः षोडशमात्राभिरन्ययातं विरेचयेत् एवं सधूमः प्राणानामायामः कथितो मुने आधारे लिङ्गनाभिप्रकटितहृदये तालुमूले ललाटे द्वे पत्रे षोडशारे द्विदश दशदलद्वादशार्धे चतुष्के वासान्ते बालमध्ये टफ कठसहिते कण्ठदेशेश्वराणां
हंक्षं तत्त्वार्थयुक्तं सकलदलगतं वर्णरूपं नमामि। शनैः षोडशमात्राभिरन्यया तं विरेचयेत् एवं सधूमः प्राणानामायामः कथितो मुने। आधारे लिङ्गनाभिप्रकटितहृदये तालुमूले ललाटे द्वे पत्रे षोडशारे द्विदश दशदलद्वादशार्धे चतुष्कं वासान्ते बालमध्ये डफकठसहिते कण्ठदेशे स्वराणां हंक्षं तत्त्वार्थयुक्तं सकलदलगतं वर्णरूपं नमामि। अरुणकमलसंस्था तद्रजः पुञ्चवर्णा हरनियमितचिह्ना पद्मतन्तुस्वरूपा रविहृदवहराका नायकास्यस्तनाढ्या सकृतभियदि चित्ते संवसेत् स्यात् समुक्तः। स्थितिः सैवा गतिर्यात्रा मतिश्चिन्तास्तुतिर्वचः अहं सर्वात्मको देवस्तुतिः सर्वं त्वदर्चनम्। अहं देवी न चान्योऽस्मि ब्रह्मैवाहं न शोकभाक् सच्चिदानन्दरूपोऽहं स्वात्मानमिति चिन्तयेत्। प्रकाशमानां प्रथमे प्रयाणे प्रतिप्रयाणेऽप्यमृतायमानाम् अन्तःपदव्यामनुसञ्चरन्तीमानन्दरूपामबलां प्रपद्ये। ततो निजब्रह्मरन्ध्रे ध्यायेत्तं गुरुमीश्वरम् उपचारैर्मानसैश्च पूजयेत्तु यथाविधि। स्तुवीतानेन मन्त्रेण साधको नियतात्मवान् गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुरेव परं ब्रह्म तस्मै श्रीगुरवे नमः। इति श्रीदेवी भागवते एकादशस्कन्धे प्रथमोऽध्यायः।